Welcome to class 10 of Bhishma Stuti. We shall do the revision at the end, since we will be completing the Bhishma Stuti today and I will recite all the verses at the end. So we will directly go to the new verse today, which is verse number 37. 37, yes, 37 is the new verse for today. गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो. सौम्या भगिनी. स्वनिगमम् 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 अपहाय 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 मत्प्रतिज्ञाम् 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 ऋतमधिकर्तुम् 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 अवप्लुतो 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 रथस्थः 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 धृतरथचरणः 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 अभ्ययात् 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 चलद्गुः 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 हरिरिव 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 हन्तुमिभम् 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 गतोत्तरीयः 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 स्वनिगममपहाय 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 मत्प्रतिज्ञाम् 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 ऋतमधिकर्तुम् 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 अवप्लुतो रथस्थः अवप्लुतो रथस्थः अवप्लुतो रथस्थः धृतरथचरणः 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 अभ्ययाच्चलद्गुः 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 हरिरिव हन्तुम् हरिरिव हन्तुम् हरिरिव हन्तुम् इभङ्गतोत्तरीयः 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 स्वनिगममपहाय मत्प्रतिज्ञाम् स्वनिगममपहाय मत्प्रतिज्ञाम् स्वनिगममपहाय मत्प्रतिज्ञाम् ऋतमधिकर्तुमवप्लुतो रथस्थः ऋतमधिकर्तुमवप्लुतो रथस्थः ऋतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाच्चलद्गुः
धृतरथचरणोद्भयाच्चलद्गुः धृतरथचरणोद्भयाच्चलद्गुः Repeat. धृतरथचरणोभ्ययाच्चलद्गुः Once more. धृतरथचरणोभ्ययाच्चलद्गुः हरिरिव हन्तुमि भङ्गतोत्तरीयः. हरिरिवहन्तुमि भङ्गतोत्तरीयः हरिरिवहन्तुमि भङ्गतोत्तरीयः Whole verse. स्वनिगममपहाय मत्प्रतिज्ञां ऋतमधि Correct. Continue. ऋतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोभ्ययाच्चलद्गुः हरिरिवहन्तुमि भङ्गतोत्तरीयः Once more. स्वनिगममपहाय मत्प्रतिज्ञां ऋतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोभ्ययाच्चलद्गुः हरिरिवहन्तुमि भङ्गतोत्तरीयः Good. Next verse, Mahati. शीतविशिखा शीतविशिखा हतः विशीर्णदंशः क्षतजपरिप्लुतः आततायिनो मे प्रसभमभिससार मद्वधार्थम् सभवतु मे भगवान् गतिर्मुकुन्दः शितिविशिखहतः विशीर्णदंशः क्षतजपरिप्लुतः आततायिनो मे प्रसभमभिससार मद्वधार्थम् सभवतु मे भगवान् गतिर्मुकुन्दः शीतविशिखहतो विशीर्णदंशः
शीतविशिखहतो विशीर्णदंशः क्षतज परिप्लुत आततायिनो मे क्षतज परिप्लुत आततायिनो मे क्षतज परिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थम् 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 स भवतु मे भगवान् गतिर्मुकुन्दः स भवतु मे भगवान् गतिर्मुकुन्दः स भवतु मे भगवान् गतिर्मुकुन्दः Whole verse. शितविशिखहतो विशीर्णदंशः क्षतज परिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थम् स भवतु मे भगवान् गतिर्मुकुन्दः Good. Next sloka also you only repeat. So a couple of you have asked a doubt whether the first word is Shiti or Shita Vishikha. Shita Vishikha is the patha that is there with the commentator also and in multiple books. That sounds the best. So we will stick with Shita Vishikha only as shown in the slide. So what we learned now is the patha we will hold on to. 39. Vijayaratha विजयरथ विजयरथ Kutumbe कुटुम्बे कुटुम्बे Attatotre आत्ततोत्रे आत्ततोत्रे Dhritahaya धृतहय धृतहय Rashmini रश्मिनि रश्मिनि Tachriye Kshaniye तच्छ्रिये क्षणीये तच्छ्रिये क्षणीये Bhagavati भगवती भगवती Ratirastu रतिरस्तु रतिरस्तु Me Mumurshoho मे मुमूर्षोः मे मुमूर्षोः Yamiha Nirikshya यमिह निरीक्ष्य यमिह निरीक्ष्य Hatagataha हतागताः हतागताः Sarupam स्वरूपं स्वरूपं Vijayaratha Kutumbe विजयरथकुटुम्बे विजयरथकुटुम्बे Attatotre आत्ततोत्रे आत्ततोत्रे Dhritahaya Rashmini धृतहय रश्मिनि धृतहय रश्मिनि Tachriye Kshaniye तच्छ्रिये क्षणीये तच्छ्रिये क्षणीये Bhagavati Ratihi भगवति रतिः भगवति रतिः Astu me Mumurshoho अस्तु मे मुमूर्षोः अस्तु मे मुमूर्षोः Yamiha Nirikshya यमिह निरीक्ष्य यमिह निरीक्ष्य Hatagatas Sarupam हतागताः स्वरूपं हतागताः स्वरूपं Vijayaratha Kutumba Attatotre विजयरथकुटुम्ब आत्ततोत्रे विजयरथकुटुम्ब आत्ततोत्रे Dhritahaya Rashmini Tachriye Kshaniye
धृतः यरश्मिनि तच्छ्रिये क्षणीये धृतः यरश्मिनि तच्छ्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोः भगवति रतिरस्तु मे मुमूर्षोः भगवति रतिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हतागताः स्वरूपम् यमिह निरीक्ष्य हतागताः स्वरूपम् यमिह निरीक्ष्य हतागताः स्वरूपम् विजयरथकुटुम्ब आत्ततोत्रे धृतः यरश्मिनि तच्छ्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हतागताः स्वरूपम् Next, verse 40, Soumya Bhagini. ललितगति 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 विलास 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 वल्गुहास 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 प्रणय निरीक्षण प्रणय निरीक्षण प्रणय निरीक्षण कल्पित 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 उरुमानाः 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 कृतमनुकृतवत्यः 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 उन्मदान्धाः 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 प्रकृतिमगन् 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 किल यस्य किल यस्य किल यस्य गोपवध्वः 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 ललितगतिविलास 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 वल्गुहास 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 प्रणय निरीक्षण प्रणय निरीक्षण प्रणय निरीक्षण कल्पितोरुमानाः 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 कृतमनुकृतवत्यः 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 उन्मदान्धाः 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 प्रकृतिमगन् किल प्रकृतिमगन् किल प्रकृतिमगन् किल यस्य गोपवध्वः यस्य गोपवध्वः यस्य गोपवध्वः ललितगतिविलास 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 वल्गुहास प्रणय निरीक्षण वल्गुहास प्रणय निरीक्षण वल्गुहास प्रणय निरीक्षण वल्गुहास
प्रणयनिरीक्षण वल्गुहास प्रणयनिरीक्षण प्रणय निरीक्षण कल्पितोरुमानाः प्रणयनिरीक्षण कल्पितोरुमानाः प्रणयनिरीक्षण कल्पितोरुमानाः ललितगतिविलासवल्गुहास प्रणय निरीक्षण कल्पितोरुमानाः ललितगतिविलासवल्गुहास प्रणयनिरीक्षण कल्पितोरुमानाः ललितगतिविलासवल्गुहास प्रणयनिरीक्षण कल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः कृतमनुकृतवत्य उन्मदान्धाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन् किल यस्य गोपवध्वः प्रकृतिमगन् किल यस्य गोपवध्वः प्रकृतिमगन् किल यस्य गोपवध्वः ललितगतिविलासवल्गुहास प्रणयनिरीक्षण कल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन् किल यस्य गोपवध्वः. Good. Next sloka also continue. मुनिगण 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 नृपवर्य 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 संकुलेन्तः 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 सदसि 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 युधिष्ठिर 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 राजसूये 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 येषाम् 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 अर्हणमुपपेदे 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 ईक्षणीयः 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 मम दृशिगोचरः मम दृशिगोचरः मम दृशिगोचरः एष आविरात्मा एष आविरात्मा एष आविरात्मा मुनिगणनृपवर्य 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 संकुलेन्तः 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 सदसि युधिष्ठिर सदसि युधिष्ठिर सदसि युधिष्ठिर राजसूय एषाम् राजसूय एषाम् राजसूय एषाम् अर्हणमुपपेदे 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 ईक्षणीयः ईक्षणीयः
ईक्षणीयः मम दृशिगोचरः मम दृशिगोचरः मम दृशिगोचरः एष आविरात्मा एष आविरात्मा एष आविरात्मा मुनिगणनृपवर्यसङ्कुलेन्तः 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 सदसि युधिष्ठिरराजसूय एषाम् सदसि युधिष्ठिरराजसूय एषाम् सदसि युधिष्ठिरराजसूय एषाम् अर्हणमुपपेद ईक्षणीयः अर्हणमुपपेद ईक्षणीयः अर्हणमुपपेद ईक्षणीयः मम दृशिगोचर एष आविरात्मा मम दृशिगोचर एष आविरात्मा मम दृशिगोचर एष आविरात्मा होल श्लोक मुनिगणनृपवर्यसङ्कुलेन्तः सदसि युधिष्ठिरराजसूय एषाम् अर्हणमुपपेद ईक्षणीयः मम दृशिगोचर एष आविरात्मा तमिममहम् तमिममहम् अजम् अजम् शरीरभाजाम् शरीरभाजाम् हृदि हृदि धिष्ठितम् धिष्ठितम् आत्मकल्पितानाम् आत्मकल्पितानाम् प्रतिदृशमिव प्रतिदृशमिव नैकधार्कमेकम् नैकधार्कमेकम् समधिगतोऽस्मि समधिगतोऽस्मि विधूतभेदमोहः विधूतभेदमोहः तमिममहमजम् तमिममहमजम् शरीरभाजाम् शरीरभाजाम् हृदि धिष्ठितम् हृदि धिष्ठितम् आत्मकल्पितानाम् आत्मकल्पितानाम् प्रतिदृशमिव नैकधार्कमेकम् प्रतिदृशमिव नैकधार्कमेकम् प्रतिदृशमिव नैकधार्कमेकम् समधिगतोऽस्मि
समधिगतोऽस्मि विधूतभेदमोहः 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 तमिममहमजं शरीरभाजाम् तमिममहमजं शरीरभाजाम् तमिममहमजं शरीरभाजाम् हृदि हृदि धिष्ठितमात्मकल्पितानाम् हृदि हृदि धिष्ठितमात्मकल्पितानां हृदि हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकम् प्रतिदृशमिव नैकधार्कमेकम् प्रतिदृशमिव नैकधार्कमेकम् समधिगतोऽस्मि विधूतभेदमोहः समधिगतोऽस्मि विधूतभेदमोहः समधिगतोऽस्मि विधूतभेदमोहः Whole verse. तमिममहमजं शरीरभाजाम् हृदि हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकम् समधिगतोऽस्मि विधूतभेदमोहः Good. Very good. So now I will chant all these 11 verses that are there for the recording's sake, and then we'll move on to contemplation and see how many we can contemplate today. Okay. Shri Bhishma Uvacha Iti matirupakalpita vitrishna Bhagavati Sattvata Pungave Vibhumni Svasukhamupagate Kvachidvihartum Prakritimupeयुषि यद्भवप्रवाहः त्रिभुवनकमनन्तमालवर्णं रविकरगौरवराम्बरन्दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवद्या युधितुरगरजो विधूम्रविश्वक्कचलुलितश्रमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमानत्वचि विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथन्निवेश्य स्थितवति परसैनिकायुरक्ष्णा हृतवति पार्थसखेरतिर्ममास्तु व्यवहितपृतनामुखं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञां ऋतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाच्चलद्गुः हरिरिवहन्तुमिभङ्गतोत्तरीयः शितिविशिखहतो विशीर्णदंशः क्षतजपरिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आत्ततोत्रे
धृतहयरश्मिनि तच्छ्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हता गताः स्वरूपम् ललितगतिविलासवल्गुहासप्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन् किल यस्य गोपवध्वः मुनिगणनृपवर्यसङ्कुलेन्तः सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपपेद ईक्षणीयः मम दृशि गोचर एष आविरात्मा तमिममहमजं शरीरभाजाम् हृदि हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः. That is the end of Bhishma Stuti.